प्रिय श्रोतारः नमस्कारः। आकाशवाण्याः पक्षतः 21-द्विसहस्रतम ख्रीस्ताब्दस्य शुभकामनाः। संस्कृत साप्ताहिकी कार्यक्रमस्य नूतनवर्षस्य प्रथमम् अंकम् आदाय अद्य भवतां भवतीनां च मनोरञ्जनाय उपस्थितोऽहं कार्यक्रम प्रस्तोता पुरुषोत्तम शर्मा। सुहृद्वराः श्रोतारः, कोविड-19 महामारीं विरुध्य अस्माकं राष्ट्रम् एकीभूय युध्यति। भवन्तोऽपि अस्माभिः सह सरल सुरक्षोपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकीं दूरतां परिपालयन्तु, नियमितान्तराले पाणिपादं च प्रक्षालयन्तु। मित्राणि, अद्यतने कार्यक्रमे सर्वादौ सुभाषितप्रभागे महाभारतस्य शान्तिपर्वणः उद्योगविषयकं सुभाषितं प्रस्तौति संस्कृतसङ्गीतनिपुणः मम सहयोगी नरेन्द्रदत्त सेमवालः। शृणुमस्तावत् सुभाषितम्। विद्या तपो वा विपुलं धनं वा सर्वं ह्येतत् व्यवसायेन शक्यम् बुद्ध्या यत्तं तन्निवसेद्देहवत्सु तस्मात् विद्यात् व्यवसायं प्रभूतम्। विद्या, तप तथा प्रचुर धन ये सब उद्योग से ही प्राप्त होते हैं। वह उद्योग प्राणियों में बुद्धि के अधीन होकर रहता है। अतः उद्योग को ही समस्त कार्यों की सिद्धि का साधन समझें। सहृदयाः श्रोतारः, उद्योगमहत्वबोधकोऽयं श्लोकः अस्मान् कर्तव्यपथि अग्रेसर्तुं प्रबोधयति। संस्कृतज्ञानस्य विस्ताराय समारब्धः एतत् कार्यक्रमः अपि अस्माकं परिश्रमेणैव सफलतां यास्यति। अतः कर्मपराः वयं साम्प्रतं प्रसङ्गं श्रोष्यामः। अत्र प्रभागे संस्कृतविदुषा डॉक्टर जीतरामभट्ट महोदयेन विरचितां सूर्यस्तुतिं प्रस्तौति मधुरकण्ठकलिता क्रियाशीलवती मम सहयोगिनी लता वसिष्ठः। प्रभो सूर्यरूपे विभासि त्वमेव विभो दीप्यते चन्द्ररूपं तवेव त्वमेवाग्निरूपे त्वमाकाशरूपे प्रभो वायुरूपे त्वमेवासि प्राणः गिरित्वं धरा वृक्षनद्यस्त्वमेव प्रभो पुष्परूपे त्वदीयो विकासः त्वमेवात्मरूपे शरीरेषु दीप्तः विभो स्वरूप प्रभो नो नमस्ते। शिशुस्त्वं हि माता पिता च त्वमेव कुटुम्बं त्वमेव त्वमेवासि स्नेहः त्वमेवासि दिव्य च मित्रं त्वमेव प्रभो त्वं हि वेत्तं त्वमेवासि सौख्यम् त्वमेवासि शिष्यः गुरुश्चापि दीक्षा त्वमेवासि वेद स्मृतिग्रन्थसारः त्वमेवासि दृश्यं त्वमेवाप्यदृश्यं विभो स्वरूप प्रभो नो नमस्ते। विभो स्वरूप प्रभो नो नमस्ते। आदित्यवन्दनपरां श्रुतिमाकर्ण्य आत्मानं धन्यं मन्ये। मित्राणि, अहोरात्रं वयम् अधिविश्वं प्रवर्तमानान् घटनाक्रमान् विभिन्नासु भाषासु शृणुमः। साप्ताहिकं विवरणं साप्ताहिक्यो जगद्वार्ताः प्रस्तौति मम सहयोगिनी सुषमा कुमारी। प्रस्तूयन्ते साप्ताहिक्यो वार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना गुजरातराज्ये राजकोटे अखिल भारतीय आयुर्विज्ञान संस्थान एम्स इत्यस्य शिलान्यासो विहितः। शिक्षामन्त्रिणा रमेश पोखरियाल निशंकेन 10-12 कक्षायाः नूतनवर्षीय सीबीएसई इति केन्द्रीय माध्यमिक शिक्षा मण्डलीय परीक्षायाः कृते दिनाङ्कोद्घोषणा विहिता। परीक्षाः मई 4 दिनाङ्कात् भविष्यन्ति।
प्रधानमन्त्रिणा नरेन्द्रमोदिना वैश्विक आवासीय प्रविधि समाह्वान भारत इत्यान्तर्गतं लाइट हाउस परियोजनाः शुभारम्भिताः। प्रशासनिक कृषक संघटनानां च मध्ये षष्ठम स्तरीये सञ्जाते सम्भाषणे चतुर्षु प्रकरणेषु प्रकरणद्वयम् अनुशंसितम्। देशे कोविड-19 महामार्याः सूच्यन्त्यः प्रवेशौषधाभियानस्य पूर्वाभ्यासः असम आन्ध्रप्रदेश पंजाब गुजरात राज्येषु च सफलतया सम्पन्नः। कोरोना विषाणोः नूतन स्वरूपं नियन्त्रयितुम् उत्तरप्रदेशीय मुख्यमन्त्रिणा अधिकारिणः आवश्यकोपायाः विधातुं निर्दिष्टाः। प्रिय श्रोतारः, अधुना सरामः ज्ञान विज्ञान प्रभागं प्रति। ज्ञान विज्ञान परिपूर्णमस्ति संस्कृतं वाङ्मयम्। संस्कृत समाराधकानां विदुषां महता परिश्रमेण ग्रन्थेषु निगूढं ज्ञानम् आधुनिके कालेऽपि न हि केवलं जीवति प्रत्युत तथैव उपयोगित्वेन ग्राह्यं च वर्तते। अस्यामेव विद्वत् परम्परायां सम्प्रति कार्यक्रमस्य ज्ञान विज्ञानाख्ये अनुबन्धे प्रोफेसर सी उपेन्द्ररावः निज ज्ञान प्रकर्षेण अस्मान् उपकरिष्यति। भवता सह साक्षात्कार सपर्यायै समुपस्थितास्ति मम सहयोगिनी मुदितमना मुदिता वेतालः। संस्कृत साप्ताहिकी इति कार्यक्रमे अद्य अस्माभिः साकं संयुक्ताः सन्ति संस्कृत पाली तेलुगु चेति भाषात्रयस्य विद्वांसः। नैकेषु देशेषु संस्कृत भाषायाः शिक्षणरतः देहल्यास्थे जवाहरलाल नेहरू विश्वविद्यालये संस्कृत पाली प्राकृत भाषायाः शिक्षकः कविः विद्वांसः प्रोफेसर सी उपेन्द्र राववर्यः। मान्यः उपेन्द्रवर्यः, स्वागतं विदधामि। अहं मुदिता वेतालः, आकाशवाण्याः संस्कृत साप्ताहिकी इत्यस्मिन् कार्यक्रमे। धन्यवादाः महोदय, सर्वप्रथमं तु अहं ज्ञातुमिच्छामि यत् भवान् मूलतः तेलुगु भाषी वर्तते। संस्कृतं प्रति भवतः अभिरुचिः कथं जाता? महान् सन्तोषः। यतोहि संस्कृत भाषा अस्माकं भारतीय संस्कृतेः आधारभूता काचन विशिष्टा भाषा वर्तते। भारतीय संस्कृतिं समग्ररूपेण ये ज्ञातुमिच्छन्ति तैः अवश्यमेव संस्कृतं पठनीयं भवति। यद्यपि अद्यत्वे वयं तेलुगु, तमिळ, भोजपुरी, हिन्दी इत्यादि भाषासु भाषणं कुर्मः, तथापि संस्कृत भाषा अस्माकं भारतराष्ट्रस्य काचन प्राचीना भाषा विद्यते। तदर्थम् अहं संस्कृताध्ययनं बाल्यादेव कृतवान्। तदनन्तरं संस्कृतसाहित्ये विद्यमानानां महाकाव्यानां शास्त्राणां पठनेन संस्कृतसाहित्ये मम अभिरुचिः प्रवृद्धा जाता। प्रोफेसर उपेन्द्रवर्यः, भवान् जवाहरलाल नेहरू विश्वविद्यालये दीर्घकालात् शिक्षणकार्यं विदधाति। जवाहरलाल नेहरू विश्वविद्यालये संस्कृत भाषायाः तन्निहितस्य ज्ञानविज्ञानस्य च शिक्षणस्य कीदृशी स्थितिरस्ति? कृपया एतस्य विषये बोधयन्तु श्रोतृवर्यान्। जवाहरलाल नेहरू विश्वविद्यालये संस्कृत भाषायाः, संस्कृत साहित्यस्य च, संस्कृत साहित्ये विद्यमानस्य ज्ञानविज्ञानस्य च शिक्षणं सुचारुरूपेण भवति। तत्राहं विविधान् विषयान् पाठयाम्येव, परन्तु विशेषरूपेण बहुवर्षपर्यन्तमहं संस्कृतभाषाबोधनं कृतवान्। अस्मत् प्रशिक्षिताः बहवः छात्राः अध्यापकपदेषु सम्प्रति नियुक्ताः जाताः। महदिदं प्रमोदस्थानम् अस्माकं। तत्र संस्कृतस्य विविधेषु विषयेषु बोधनं भवति। यथा वेदानां विषये विविधशास्त्राणि वयं पाठयामः। न्यायशास्त्रं, वैशेषिकशास्त्रं, वेदान्तशास्त्रं, तुलनात्मक अलङ्कारशास्त्रं, संस्कृतसाहित्ये सामाजिकं चिन्तनं, संस्कृतसाहित्ये राजनैतिकं चिन्तनं, पालीभाषा अपि तत्र पाठ्यते। पालीभाषायां यत् साहित्यं भवति, अट्ठकथासाहित्यं, तदपि पाठ्यते। इत्थं तत्र विविधेषु विषयेषु नवीनरूपेण, तुलनात्मकरूपेण च संस्कृतसाहित्यस्य सुचारुरूपेण बोधनं प्रचलति। महोदयः, भवद्भिः नैकेषां देशानां यात्रा कृतास्ति। कम्बोडियादेशे भवान् विजिटिंग प्रोफेसर इति अतिथिरूपेणापि संस्कृतं पाठितवान्। तत्र छात्राणां मध्ये संस्कृतं प्रति कीदृशी रुचिः अवलोकिता भवद्भिः? सत्यम्, अहं बहुदेशेषु यात्रां कृतवान्, परन्तु अहं सर्वदा एतत् आश्चर्यम् अनुभूतवान् यत् यत्र यत्र अहं गतवान् तत्र तत्र तेषु देशेषु विद्यमानासु तासु भाषासु संस्कृतशब्दाः मया दृष्टाः। विशेषतः अहं कम्बोडिया राष्ट्रे अभ्यागताचार्यरूपेण सुदीर्घकालपर्यन्तं कार्यं कृतवान्। भवता ज्ञातव्यम्, आधुनिक कम्बोडिया राष्ट्रं किमपि नास्ति।
तत्र विशेषः किमपि नास्ति, परन्तु प्राचीन कम्बोडिया राष्ट्रे अस्माकं भारतीया संस्कृतिः सर्वत्र विस्तृता आसीत्। तत्र विद्यमानेषु शिलाशासनेषु संस्कृतशब्दाः प्रभूतरूपेण दृष्टाः भवन्ति। तत्र बहु शिलाशासनानि सन्ति, संस्कृते एव तानि शिलाशासनानि निर्मितानि। उदाहरणार्थं द्वितीय ईशानवर्मणा वाट् थिपेडी इत्यत्र एकं शिलाशासनं निर्मितं। तत् अहं पठितवान्। यदा यदा मम समयः आसीत् तदा तदा अहं शिलाशासनेषु तत्र उपलभ्यमानेषु तालपत्रग्रन्थेषु च शोधकार्यं कृतवान्। तत्र विशेषरूपेण अस्मिन् शिलाशासने विद्यमानम् एकं श्लोकं पश्यन्तु भवन्तः। नमो नङ्गाङ्ग निर्भङ्ग सङ्गिनेऽपि विरागिणे अङ्गनापतनालिङ्ग लीनार्थाङ्गाय शम्भवे इति एषः परमरमणीयश्लोकः तत्र मया दृष्टः। अस्मिन् विषये बहवः भारतीयाः न जानन्ति, परन्तु तत्र पूर्वं विद्यमानाः फ्रेञ्च् देशस्य केचन विद्वांसः बहुकार्यं कृतवन्तः अस्मिन् विषये। तत्र विशेषरूपेण जार्ज सीडस् इत्यस्य महाभागस्य अस्मिन् विषये महान् परिश्रमः विद्यते। अस्माभिः एते विषयाः ज्ञातव्याः भवन्ति यत् कथम् अस्माकं संस्कृतभाषा विविधेषु राष्ट्रेषु प्राचीनकाले एव प्रविष्टा, कथम् अस्माकं भारतीया संस्कृतिः विविधेषु राष्ट्रेषु प्रविष्टा इत्येते विषयाः अस्माभिः ज्ञातव्याः सन्ति। तेनैव वयं संस्कृतस्य महत्त्वं ज्ञातुं शक्नुमः। महोदय, भवान् संस्कृत, पाली, तेलुगु एतासां भाषाणां विद्वांसो वर्तते। वयं ज्ञातुमीहे यत् एतासां भाषाणां मध्ये कीदृशः अन्तर्सम्बन्धः परिलक्ष्यते भवद्भिः। तेलुगु संस्कृत भाषयोर्मध्ये महान् सम्बन्धः विद्यते। तत्र 50% शब्दाः संस्कृत भाषातः एव समागताः सन्ति। तेलुगु भाषायाः व्याकरणं संस्कृत व्याकरणाधारितं विद्यते। तेलुगु भाषायाः प्रथमं व्याकरणं संस्कृत भाषायामेव विरचितं। तत्र प्राचीन कवीनां काव्यानि यदा भवान् पश्यति तत्र सर्वेषु तेषु तेलुगु काव्येषु संस्कृत शब्दानां भूयस्त्वं परिलक्ष्यते। तदर्थम् उभयोः भाषयोः महान् सम्बन्धः भवति। महोदयः, भवद्भिः आकाशवाण्याः कृते समयः कल्पितः। एतस्य कृते भूरिशो धन्यवादाः। धन्यवादाः। नमो नमः। चलो मिलकर एक शुरुआत करें, चलो एक फैसला आज करें, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे, चलो एक इरादा करते हैं, चलो कुछ वादा करते हैं, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे। प्रिय श्रोतारः, इदानीम् अग्रे सरामः संस्कृत दर्शन प्रभागं प्रति, यत्र अधिविश्वं संस्कृत प्रचाराय विधीयमानं नाना गतिविधि संदर्भ ख्यापकम् इदं संस्कृतमयं विवरणम् उपस्थापयति मम सहयोगी युवकविः युवराज भट्टराई। राष्ट्रीय स्वयंसेवक संघस्य नेता समाजसेवी च इन्द्रेश कुमार वर्यः डॉक्टर भागीरथ प्रसाद त्रिपाठी वर्यस्य साहित्यिक कार्याधारितस्य ट्रांसफॉर्मेशन वागीश शास्त्री एन ओवरव्यू ऑफ हिज लाइफ इत्याख्यस्य पुस्तकस्य कृतवान् अवलोकनम्। प्रोक्तवांश्च यत् विदेशेषु संस्कृत प्रसारे प्रोफेसर वागीश शास्त्रिणः वर्तते महत्वपूर्णा भूमिका। भारतीय शिक्षण मंडल गुरुकुल प्रकल्पस्य सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य च संयुक्त तत्वावधाने दिसम्बर 27 समायोजितः काव्यकल्लोलिन्याः चतुर्थः कल्लोलः, यत्र कुलपतिवर्यस्य राजाराम शुक्लवर्यस्य आध्यक्षे संस्कृत युवकवीनाम् आन्तर्जालिकः कवि समवायः समनुष्ठितः। जम्मूकश्मीरे डीडीसी इति जनपद विकास परिषद निर्वाचनेषु विजयश्रिया समलंकृतैः सदस्य चतुष्टयै संस्कृत भाषया पदगोपनीयतायाः शपथ वचनम् अंगीकृत्य संस्कृतस्य गौरवम् अस्ति वर्धितम्। लखनौस्थस्य उत्तर प्रदेश संस्कृत संस्थानस्य स्थापना दिवसः दिसम्बर 31 अन्तर्जालीय माध्यमेन परिपालितः। महर्षि पतञ्जलि संस्कृत संस्थानेन मम गृहं संस्कृत गृहम् इत्यभियान प्रवर्तनार्थं मध्यप्रदेशस्य भोपाल नगरस्थं पंचशील नगरं प्रचितमस्ति, यदन्तर्गतम् अत्रत्याः आबाल वृद्धाः जनाः संस्कृत सम्भाषण दक्षाः विधास्यन्ते।
बालाः अस्माकं राष्ट्रस्य संस्कृतभाषायाश्च समुन्नायकाः। तेषाम् अभिव्यक्तिरपि संस्कृतकार्यक्रमे महत्वाधायिनी। वयं जानीमः यत् कथा बालानां चित्तमाकर्षयति, प्रेरयति च। अद्य बालमनोवल्लरीति प्रभागे संस्कृतबालकथां प्रस्तौति दिल्ली विश्वविद्यालयस्य वेंकटेश्वर महाविद्यालयस्य स्नातककक्षायाः छात्रा भुवि पाण्डेयः। एकस्मिन् नगरे एकः धनिकः प्रतिवसति स्म। तस्य एकः आज्ञाकारी मूर्खः भृत्यः आसीत्। धनिकः तं यथा आदिशति स्म स तथैव करोति स्म। बुद्धिः प्रयोगं कदापि न करोति स्म। एकदा धनिकः तं लवणम् आनेतुम् आदिशत्। सः आपणं गत्वा जीर्णे वस्त्रे लवणं बद्ध्वा आनयत्। मार्गे जीर्णवस्त्रात् सर्वं लवणं भूमौ अपतत्। ततः क्रोधेन धनिकः तम् अवदत्, रे मूर्ख, किं कोऽपि लवणमपि जीर्णे वस्त्रे आनयति? भविष्ये वस्तूनि मञ्जूषायाम् एव आनय। अत्रान्तरे धनिकस्य पुत्रः भृत्यं विडाल शावकम् आनेतुम् अकथयत्। भृत्यः तं शावकं मञ्जूषायां निक्षिप्य दृढवस्त्रेण बद्ध्वा आनयति। श्वास अवरोधेन शावकः मृत्युम् उपगतः। एतत् दृष्ट्वा धनिकः भृत्यं कथयति यत् भो मूर्ख, किं न जानासि यत् पशून् दोरकेण बद्ध्वा एव आनेतव्यम्? अग्रिम दिवसे धनिकस्य भार्या भृत्यं दुग्धम् आनेतुं प्रेषयति। सः आपणं गत्वा पात्रे दुग्धं नीत्वा पात्रं च दोरकेण बद्ध्वा कर्षणं कृत्वा आनयति। मार्गे पात्रं लुठति, सर्वं दुग्धं च भूमौ पतति। निराशो भूत्वा धनिकः भृत्यं वदति, भो महापण्डित, दूरम् अपसर, कृष्णं भवतु ते मुखम्। एतत् श्रुत्वा आज्ञापालकः भृत्यः बहिः गत्वा कज्जलेन मुखं संलिप्य प्रत्यागच्छति। तम् एवं विलोक्य धनिकः स्वभालं हस्तेन ताडयति, कथयति च, वरं भृत्यविहीनस्य जीवितं श्रमपूरितं, मूर्खभृत्यस्य संसर्गात् सर्वं कार्यं विनश्यति। मित्राणि, अस्मासु एकत्वभावं भरति अस्मदीया सनातन संस्कृतिः। सत्यपि भाषागत वैविध्ये कथं देशः एकत्वं समाधत्ते इति जानीमः अग्रिमे एकं भारतं श्रेष्ठं भारतम् इति प्रभागे, यत्र मुदिता वेतालः अद्य संस्कृत हिन्दी तेलुगु चेति भाषात्रयीम् अवलम्ब्य पञ्चवाक्यानि अस्मान् ज्ञापयत्। प्रथमं वाक्यमस्ति, भवतः नाम किम? पहला वाक्य है, आपका क्या नाम है? तेलुगु में मी पेरु एमिति। द्वितीयं वाक्यमस्ति, मम नाम गोपालः अस्ति। दूसरा वाक्य है, मेरा नाम गोपाल है। तेलुगु में ना पेरु गोपाल। तृतीयं वाक्यमस्ति, भवान प्रातः किम करोति? तीसरा वाक्य है, आप प्रातः क्या करते हैं? तेलुगु में मीरु उदयाना एमि चेस्तारु। चतुर्थं वाक्यमस्ति, अहं प्रातः काले भ्रमितुं गच्छामि। चौथा वाक्य है, मैं प्रातः काल घूमने जाता हूँ। तेलुगु में नेनु उदयान्ने नडुस्तानु। पंचमं वाक्यमस्ति, प्रातः भ्रमण स्वास्थ्याय लाभप्रदं भवति। पांचवा वाक्य है, प्रातः घूमना स्वास्थ्य के लिए लाभदायक होता है। तेलुगु में उदयं नडका आरोग्यानिकी लाभदायकम्। श्रोतारः, अस्मिन् सप्ताहे घटितानाम् इतिहासगतानां वृत्तानां स्मरणमुद्दिश्य इदानीं प्रस्तौमि आन्वीक्षिकी प्रभागम्। दिसम्बर 29 रामायणस्य प्रचारकस्य रामानन्दसागरस्य जन्मदिवसः अवर्तत। दिसम्बर मासस्य 30 दिनाङ्के प्रसिद्ध साहित्यकारस्य कन्हैयालाल माणिकलाल मुंशी इत्यस्य, प्रसिद्ध भाषावैज्ञानिकस्य रघुवीरस्य, अथ च ओम जय जगदीश हरे इति आर्तिक्याः लेखकस्य श्रद्धाराम फिल्लौरी इत्यस्य जन्मदिवस अवर्तत। जनवर्याः प्रथमे दिने संस्कृतप्रेमी साहित्यकारश्च डॉक्टर सम्पूर्णानन्दः जन्म अलभत। प्रिय श्रोतारः, साम्प्रतं तु समागतास्ति अस्य अङ्कस्य अवसानवेला। कार्यक्रमस्य अभिनवतायै भवतां प्रतिक्रियाः अस्मान् प्रेरयन्ति। कार्यक्रमसम्बद्धाः स्वीय प्रतिक्रियाः ईमेल माध्यमेन प्रेषयितुं निवेद्यन्ते भवन्तः। तदर्थम् अस्माकं ईमेल सङ्केतो वर्तते संस्कृतसाप्ताहिकी SANSKRITSAAPTAAHIKEE@gmail.com इति। अधुना प्रयाणाय अनुज्ञापयन्तु। आगामि सप्ताहे नवमेकं रञ्जकम् अङ्कम् आदाय यथानियतं पुनर्मिलामः। तावत्पर्यन्तं नववर्षस्य शुभकामनाभिः सार्धं सादरं नमो नमः।